ओम नमः प्रणवार्थ ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने नारायणः परो व्यक्ता दण्डमव्यक्तसम्भवं मण्डस्यान्तस्तु मे लोकाः सप्तदीपा च मेदिनी। ये किंचित नमो निखिल निर्माण प्राण संहार शक्तये निर्माण प्राण संहार शक्तये हरे स्वरूप भूतायै नमस्ते ज्ञान रूपिणी तत्प्रसादात् मया पदमे रहस्य परमं श्रुतं वर्णाध्वान यथावन्मे भूयस्त्वं वक्तुमर्हति। अस्मिन् ये आगम प्रकरणम् अस्मिन् सुष्ठुतया निरूपितं 20तमे अध्याये। यथा तन्त्रसारे अस्माभिः आगमस्य षडध्वनाम् षडध्वाः अधीता तस्यैव अत्र पुनरावृत्तिर्भवति, किन्तु किञ्चित् भेदः वर्तते। वर्णाध्वान यथावन्मे भूयस्त्वं वक्तुमर्हति। पूर्वोत्तरे एकोनविंशतितमे अध्याये वर्णाध्वनां वर्णनम् आसीत्। इदानीं पुनः तत्र मन्ये अस्य स्थूणानि खननन्यायेन पुनः मे वक्तुमर्हसि यतो हि मे बुद्धौ सम्यक्तया अवतरेत। महालक्ष्मी भगवती कथयति शृणु वर्णाध्वनो रीतिम् आद्या त्रिदशपुङ्गव प्राप्नोति यत् परिज्ञानात् साधको मत्स्वरूपताम्। अस्य षडध्वनां ज्ञानस्य फलं मत्स्वरूपताम् अर्थात् भगवत्याः सायुज्यं सारूप्यं प्राप्नोति। वेद्यवेदक विनिर्मुक्तम् अच्युतं ब्रह्म यत्परम् अनस्तमितभारूपं सर्वाभिन्नम् अहं पदम्। तो यया मया सायुज्यं स्वरूपतां प्राप्नोति सा अहं कीदृशी वेद्य वेदक निर्मुक्त यत् परब्रह्म वेद्य वेदक विभाग प्रमात्र प्रमाण प्रमा भेद विनिर्मुक्तः यत् सनातनम् अच्युतं ब्रह्म वर्तते अनस्तमित प्रभारूपम् अनस्तमित प्रभारूपं नित्यमलुप्त शक्ति दृक् नित्यमलुप्त दृक् शक्ति इति अत्र वैखाने पांचरात्रागमे अनस्तमित प्रभारूप इति कथितम्। सर्वाभिन्नम् अहं पदम् सर्वत्र अनुस्यूतं सर्वेभ्यः भेदतया स्थितं मम ब्रह्मपदं वर्तते। अहं पदम् अहंता नाम सा शक्ति तदभिन्ना सदोदिता अनस्तमित भारूपा वेद्य वेदक वर्जिता। सर्वाभिन्नम् अहं पदम ये एवं आख्यातम। तदनन्तरम् अस्य शक्ति मदभिन्ना या अहंता नाम शक्ति सततोदिता या शक्ति भवति तस्याः सा नित्यमलुप दृक् शक्ति रूपा और वेद्य वेदक प्रमात्र प्रमेय भेदोत्तीर्णा सा शक्ति वर्तते। अहम इदानीं भगवती महालक्ष्मी स्वात्मानं परिचाययति। पूर्णाहंता स्वरूपात्मिका यद्वा मंत्रवीर्यात्मिका। अहम् इति पदस्य मंत्रवीर्यमपि आगमेषु उल्लेखः वर्तते। प्रकाशानन्दसाराहं सर्वतः समतां गता कोट्ययुतैकाश कोट्यंशे क्षुभिता सति। यदानीम् अखंड गुणत्रिगुणानां साम्यावस्था वर्तते तदानीं परमेश्वरानन्दसारा सर्वतः समतां गता। तदानीं सामरस्यापन्ना और तस्मिन् अनन्ते कस्मिंश्चित् क्षुद्र प्रदेशे कोटि अयुतैक अंशकोट्यंशे क्षुभिता सति। तो तस्मिन् क्षोभः कथम् उदैति? किंचित् जगज्जन्मादि हेतोः निर्वाहाय
तस्य साधनाय जगज्जन्मादि हेतुत्वं साधनाय कोटेः कोटितमे अंशे कोटि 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 युतैः एकांशे तस्मिन् एकस्मिन् कस्मिंश्चित् अंशे क्षुभिता सति यदानीं मयि क्षोभा भवति तदानीं शब्दब्रह्मस्वरूपेण स्वशक्त्या स्वयमेव हि मुक्तये खिलजीवानाम् उदेमि परमेश्वरात्। अनंतरूपे परमेश्वरे कस्मिंश्चित् क्षुद्रदेशे क्षोभमुत्पाद्य शब्दब्रह्मरूपेण ये शिशिक्षोन्मेषया प्रेरिता अहमेव उदेमि परमेश्वरात् उदेमि। ये भगवती महालक्ष्मी ब्रवीति। तदव्यक्ताक्षरं विद्धि तंत्री शब्दो यथा कल पृथग्वर्णात्मना याति स्थितये नैकधातुसा। नैकधा सतु सतु वर्णः सतु शब्द ब्रह्म स्वरूप यत् अव्यक्त अक्षरः तंत्री शब्दो यथा कलः। तंत्री इति वीणा इत्यादि वादने यथा नादः उदयति ध्वनिर्भवति स एव ध्वनिः सर्वादौ तस्मिन् वर्णाः सर्वं नामरूपात्मकं सर्वं जगत् अव्यक्तरूपेण तिष्ठति पृथग्वर्णात्मना याति। पृथग्वर्णात्मना पश्यन्ति मध्यमा इत्यादि दशासु पृथग्वर्ण अष्टवर्गात्मक रूपेण वर्णाः और तत्वात्मना पार्थक्यं भजति। स्थितये नैकधा सा नैकधा नाम अनेकधा नानात्वं प्राप्नोति। स्पष्टम्? माया प्रसूति प्रकृति ब्रह्मांड देहस्था पंचकोशाः। तो चातुरात्म्यं तदात्मना उत्पत्ति क्रमे ध्वनि लक्षणम्। इदानीम् आप्यय क्रमे सूक्ष्म वर्ण स्वरूपौसौ धारा संतान रूप धृक् पंचाध्वकोश मुक्तस्य मनिष्ठस्य विवेकिनः अनुभूति पदम याति प्रसादात् परमात्मनः। परमात्मनः प्रसादात् ये सूक्ष्म वर्ण स्वरूपः असौ धारा संतान रूप धृक् संतान वाहिकास्य भवति नादस्य शब्द ब्रह्मणः पंचाध्वकोश मुक्तस्य। तत्र पंचाध्वकोशः अत्र एवं परिभाषितम्। पंचाध्वानः भुवन पद मंत्र भुवन पद मंत्र वर्ण तत्व किं भवति वर्ण पद मंत्र तत्व षडध्वानम्। पंचाध्वान अत्र पंच षडध्व इति पक्षे पंचाध्वा इति पंच एव अध्वा स्वीकृता। भुवनाध्व पदाध्व मंत्राध्व तत्वाध्व कलाध्व पंचाध्वानः पंचाध्वकोशमुक्तस्य मन्निष्ठस्य विवेकिनः तत् अनुभूति पंचाध्वकोशमुक्तस्य पंचाध्वकोशं विहाय ये मन यह विवेकवान पुरुषः विवेकः नाम आत्मानात्म विवेकः यस्य भवति तादृशः विवेकवान पुरुषः यः मन्निष्ठः एभ्यः कोशात् विमुक्तः अनुभूति पदम याति। अनुभूति पदम स्वसंविदाकारतया मां प्रत्यभिजानाति। उत्पत्ति क्रमे ध्वनि क्रमः अप्यय क्रमे परारूपेण विज्ञेयो हि तदात्मना। अनुभूति पदम याति परमात्मनः प्रसादात् अनुभूति पदम याति। मच्चातुरात्म्यनिचयो हि विज्ञेयो मम चातुरात्मनिचयो विज्ञेयो हि तदात्मनः। न चातुरात्मनिचयः वासुदेव संकर्षण प्रद्युम्न इत्यादि चतुरात्मा यन्मम वर्तते तत् परमात्मनः प्रसादात् तदात्मना हि विज्ञेयः। ये पुरा अष्टादशमे अध्याये आसीत्। अष्टादशमे अध्याये पंचाध्व एतेषां वासुदेव संकर्षण प्रद्युम्न चतुरात्मः एतेषां तुरीय सुषुप्ति स्वप्न जागृत इति एभ्यः अन्वयः एषु वा अनुस्यूतत्वम् अन्वितत्वं प्रतिपादितम् आसीत्।
मच्चातुरात्म्य निचयो विज्ञेयो हि तदात्मला इत्येव अनुभूतिपदम्। प्रभवाप्ययोगेन भारूपध्वनिलक्षणः सकारान्तस्त्वकाराश्च अकारात् च हकारादान्त एव च। भारूपध्वनिलक्षणः प्रभवाप्ययोगेन स्थिति अप्ययः संहारः इति योगेन भारूपध्वनिलक्षणः अकारम् आरभ्य सकारपर्यन्तम् 48 वर्णात्मकं भवति। सकारान्तस्त्वकाराश्च हकाराद् आन्त एव च। प्रभवे द्वादशान्तस्तु हकारात् चतुरात्मनाम् अकारस्त्वप्यये चेतौ द्वादशान्तौ उभौ समौ। अत्र वर्णानाम् उत्पत्तिक्रमे ध्वनिलक्षणः प्रोक्तं। परारूपेण चिद्लक्षणम् अकारम् आरभ्य सकारपर्यन्तम् 48 वर्णाः। यथा स्वराः 16 स्पर्शा 25 अन्तस्थाश्चत्वारः हकार विहाय ऊष्माणः यरल श श स इति पर्यन्तं सकारान्तं प्रोक्तं। तत्र मन्ये हकारः न गणितम्। एवं हकारम् आरभ्य दीर्घ आकारपर्यन्त गणनेपि एवमेव भवति। तत्र अकारं विहाय सकारम् आरभ्य आकारपर्यन्तं गणनेपि कति भवन्ति 48। चतुरात्मा प्रभवो हकारो द्वादशान्तो भवति। अप्यये तु अकारः प्रभवे वासुदेवान् आदीनां प्रभवः हकारः द्वादशान्तः भवति। ये तत्र किम् अकारादि सकारान्त इति पक्षे हकारं विहाय भवति द्वादशान्तः और अप्यये संहारक्रमे अकारस्तथा तत्र अकारः भवति द्वादशान्तः। सकारम् आरभ्य आकार दीर्घ आकारपर्यन्तं भवति। दीर्घ आकारपर्यन्तं भवति। सकारम् आरभ्य दीर्घ आकारपर्यन्तं भवति अप्ययक्रमः। तत्र अकारः द्वादशान्ते भवति। लयक्रमे अप्ययः लय जी। प्रभवे द्वादशान्तस्तु हकाराश्चतुरात्मनाम् अकारस्तु अप्यये चेतौ द्वादशान्त उभौ समौ। स्पष्टम्? यद् हकारं विहाय हकारः सृष्टिक्रमे हकारः द्वादशान्तः भवति। अतः अस्य पृथक् गणना गृह्यते। 48 हकारः न गण्यते। अप्ययक्रमे सकारम् आरभ्य हकारम् आरभ्य आकारपर्यन्तं भवति 48 संख्या। तत् द्वादशान्तः भवति आकारः न अकारः द्वादशान्त आकारपर्यन्तम् 48 वर्णानां गणना भवति। वारणे व्यूह समूहेऽस्मिन् ज्ञानसमाधिना विश्रामोदयो व्याप्तिर्व्यक्तिरावासुदेवतः। ज्ञानसमाधिना यत्पुरा यत्प्रोक्तम् अनुभूतिपदं याति। अनुभूति कथम् अनुभूयते? यारणे व्यूह अस्मिन् व्यूह समूहे या वारणे अर्थ वर्णे भवः वारणम्। अस्मिन् व्यूह समूहे वर्णानां स्पर्श अंतस्थ और किम अंतस्थ स्पर्श अंतस्था स्पर्शाः ऊष्माणाः और किं भवन्ति अंतस्था ऊष्माणाः यरलवाः और कादिमान्ताः स्पर्शा इत्यादि व्यूहेषु ज्ञाता ज्ञेयम् और ज्ञाता ज्ञानं ज्ञेयम्। तत्र ज्ञानसमाधिना ज्ञेयं ज्ञाने प्रविलाप्य विश्रामः भवति। पश्चात् ज्ञानात् अर्थात संविद्रूपात् विश्रामः भवति, उदयः भवति,
व्याप्तिः भवति, व्याप्तिर्व्यक्तिरा वासुदेवतः, वासुदेवपर्यन्तं ये उत्पत्तिस्थितिलयः तत्र संवित् एव संविदा भवति। यद् अनुभूतिपदं यत् प्रोक्तं तस्य सुसंविदाकारायाः कारया महालक्ष्म्याः सर्वम् एतत् सिद्ध्यति। और अत्र भंग्या वासुदेवेन अविनाभावात् वासुदेवात् अभिभवति। अत्रैकैको परिज्ञेया मूर्तिर्वै त्वेवमेव हि युक्ता विश्रामपूर्वेण चतुष्केण समासतः। अत्र एकैक उपरि ज्ञेया तु एवमेव हि एकैकस्य उपरि मूर्तिः ज्ञेया विश्रामपूर्वेण विश्रामः उदयः अप्ययः इत्यादिवत् चतुष्केण वासुदेवादिभ्यः वासुदेव संकर्षणादिभ्यः एव उत्पत्ति स्थिति लय और विश्राम अप्ययः इति चिन्तनीयम्। विश्राम चिन्तयेद्देव वासुदेव सनातनम्, विश्रान्तिपदे वासुदेवं सनातनं चिन्तयेत्। अकारः यत्पुरा द्वादशान्ते यः अकारः आसीत्, पुरा प्रोक्तं सकारमारभ्य आकारपर्यन्तम् 48 तत्त्वानि सन्ति, ततः वर्णाः सन्ति, ततः अकारः भवति द्वादशान्तं। तस्मिन् अकारे अकार पुण्डरीकाक्ष पूर्वदेव सनातनात्। संकर्षणादि तत्त्वानि विश्राम्यन्ति लयेत्र हि तत्त्वसंकर्षणं देवम् आकारम् उदय स्मरेत्। आकारः वासुदेवः, आकारः संकर्षणः। कथं? यतो हि संकर्षणादि सर्वाणि तत्त्वानि संकर्षणे प्रविलीयन्ते। उदितो हि स सर्वात्मा प्रथमः सर्वकृत् स्वयं व्याप्त प्रद्युम्न देवत्तम इकार परिचिन्तयेत्। अकारः भवति वासुदेवः, आकारः संकर्षणः और ईकारः ह्रस्व ईकारः भवति प्रद्युम्नः। तत्कथं भवति? उदितो हि स सर्वात्मा प्रथमं सर्वकृत् स्वयं व्याप्त प्रद्युम्न देवं तम इकारं परिचिन्तयेत्। तम नाम प्रद्युम्नम् इकारं परिचिन्तयेत्। ततो हि सः उदितः सर्वात्मभूतः प्रथमं सर्वकृत्, तस्य सर्वकर्तृत्वं प्रद्युम्नस्य एव भवति। विविधं प्राप्यते तेन त्रयीकरमात्मना जगत् अनिरुद्ध व्यक्तिरूपम् ईकार तमनुस्मरेत्। अनिरुद्ध भवति दीर्घ ईकारः, यतो हि सम्पूर्णं तेन त्रयीकरमात्मना जगत्, त्रयीकर्म उत्पत्ति स्थिति लय यद्वा त्रिविधं यत् कर्म भवति तेन जगतः प्राप्तिर्भवति नाना रूपस्य जगतः। अतः व्याप्ति रूपम अनिरुद्धम ईकार रूपेण अनुस्मरेत्। व्यज्यन्ते शक्तयो यत्र जगत् सृष्ट्यादयोऽखिला दंडवत् सन्निवेशेन संस्थिता ह्येवमेव हि। जगत् सृष्ट्यादयः सर्वाप्यये शक्तयः अत्र अर्थात चतुष्टये चतुर्व्यूहे शक्तयः सर्वेपि शक्तयः अत्र व्यज्यन्ते अर्थात व्यक्ति भवति, ततः उत्पद्यन्ते। दंडवत् सन्निवेशेन संस्थिता ह्येवमेव। अत्र दंडः नाम दंडवत् सन्निवेशेन, यथा दंडवत् सन्निवेशेन संस्थिता ह्येवमेव हि। दंडवत् वा अखिलात् जगत्सृष्टादयो अखिलात् जगत्सृष्ट्यादयो अखिलात् अंडवत् सन्निवेशेन संस्थिता ही एवमेव हि। ये अखिलाद अंडवत् अंडरसंज्ञा मयूरांडरसंज्ञायेन अत्र एव सन्निविष्टाः सन्ति। आसकारात् रूपयुक्ता मे चतुरात्मता स्मरेत प्रभव चिंताद्या हकार द्वादशांतकम
हकारः वासुदेव तु विश्राम परिचिन्तयेत् संकर्षण सकारतम उभयम् अप्यये स्मरेत् एवमाकारतो दिव्या चिन्तये चतुरात्मतां द्विषड्कधारणानां च द्वादशाध्यात्मलक्षणं सोपानभूता यत् क्रांत्या द्वादशान्ताद्विषेत् परम् एषा सा प्रथमा रीतिर् वर्णमार्गस्य दीक्षिता। इति वर्णाद्वैत्यस्य अस्मिन् किं कुर्यात् सकारम् आरभ्य अकारपर्यन्तं यदानीं सकारम् आरभ्य अकारपर्यन्तं चिन्त्यते आकारपर्यन्तम् अष्टचत्वारिंशत् वर्णानां तदानीम् अकारः भवति वासुदेवः, आकारः भवति संकर्षणः, इकारः भवति प्रद्युम्नः, दीर्घ ईकारः भवति अनिरुद्धः। यदानीम् अकारमारभ्य सकारपर्यन्तं चिन्त्यते हकारं विहाय हकारः द्वादशाङ्कं भवति तदानीं हकारः विश्रान्तिस्थानीयः वासुदेवः, सकारः भवति संकर्षणः, अपरः शकारः भवति प्रद्युम्नः और शकार तालव्यः मूर्धन्यः तालव्यः भवति प्रद्युम्नः और मूर्धन्यः भवति अनिरुद्धः। तो सृष्टिक्रमेण संहार आप्यायक्रमेण एवं षट्कद्वयम् अर्थात द्वादशान्ते एवं चिन्तनीयम् इति ये वर्णानां पद्धतिः वर्णानां चिन्तनं कथं भवति इति यदि अनुभूति पदे प्रविष्ट यत्र स्वानुभूत्यैक एकस्तु भवति शास्त्रादिभ्यः शास्त्रादिभ्यः वर्ण पदार्थ रूपेण भावना भवति, अपरः भवति अनुभूतिपदम्। अनुभूतिपदे वर्णादिभ्यः एकैकं कृत्वा तत्र वचोभिः निरूपणं न भवति, कश्चित् ध्यानमपि न भवति। तत्र वर्णाक्षराणाम् एव अवलम्बनेन नादस्य अवलम्बनेन वर्णाक्षरेषु एव तत्तद्बुद्धिं विधाय वासुदेव संकर्षण प्रद्युम्न इत्यादि बुद्धिं कृत्वा तेन स्वविश्रान्ति परब्रह्मणि महालक्ष्म्याः अविनाभावे अविनाभावापन्ने परब्रह्मणि विश्रान्तिर्भवति इति एतावता तेषां साधना पद्धतिः प्रोक्तम्। सोपानभूता यत् क्रान्त्वा द्वादशान्ताद् विषेत् परम् एषा सा प्रथमा रीतिर् वर्णमार्गस्य दीक्षिता दर्शिता। वर्णमार्गः अस्य वर्णमार्गः नाम मातृकाक्षराणाम् अवलम्बनेन विश्रान्तिपदम् अनुभूतिपदं वा कथं प्राप्नुयात् इति अस्य रहस्यं भगवती महालक्ष्मी इन्द्राय उपदिशति। ओम पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलाय दाक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। तत्र नियम विधि परिसंख्यान विधि और अपरा किम आसीत् अपूर्व विधि त्रिश्रीणाम् अत्र परिसंख्यान संख्या न क्वापि युज्यते। प्रत्युत उपरि एकस्मिन् शिवार्गमणि दीपिका वर्तते कस्मिन् पृष्ठे अस्ति समीचीनम्। यस्मिन् मूलं भाष्यं स्थूलाक्षरे मूलं भाष्यं वर्तते तत्र तथा सति अनधीतवेदान्तानां विचारा योगात् पुरुषार्था पृष्ठसंख्या का वर्तते? पृष्ठसंख्या तत् ये पीडीएफ मम पार्श्वे नास्ति, मम पार्श्वे ग्रन्थः वर्तते। जी जी। प्रथमाध्यायस्य प्रथमपादस्य प्रथमसूत्रस्य ये तथा सति अनधीतवेदानाम् इत्यस्मात् आरभ्य अग्रे
पुरुषार्थः संभवः। यदि वेदान्तश्रवणस्य परिसंख्यापरत्वं कर्मकाण्डश्रवणनिषेधपरत्वरूपम् इति विचारः, तदा विचाराभावात् कर्मानुष्ठानः संभवः। तदभावे चित्तशुद्धि अभावात् ज्ञान अनुपपत्तिः स्यात्। तस्मात् पूर्वोक्तमेव समीचीनम्। वेदान्तश्रवणस्य परिसंख्यापरत्वं, यदि परिसंख्या तत्र वेदान्तश्रवणस्य श्रोतव्य तव्य इत्यस्मिन् परिसंख्यापरत्वं यदि कश्चित् स्वीकुर्यात्, तत्र परिसंख्यापरत्वं कर्मकाण्डश्रवणनिषेधपरत्वरूपम् इति विचारः। वेदान्तश्रवणस्य परिसंख्यापरत्वं भवति येषां किं भवति, परिसंख्या पञ्चनखा भक्षा इत्यादि परिसंख्यानविधिर्भवति। तत्र परिसंख्यानविधिपक्षे कर्मकाण्डश्रवणनिषेधपरत्वरूपं भवति। यदि कर्मकाण्डश्रवणनिषेधपरत्वं तर्हि यदि विचारः, तदा विचाराभावात् कर्मानुष्ठानः संभवः। विचारानुष्ठाने तत्र कर्मानुष्ठानं न भविष्यति। कर्मानुष्ठानं बिना चित्तशुद्धि न भविष्यति। तदनन्तरं ज्ञानानुपपत्तिः न सेत्स्यति। तस्मात् पूर्वोक्तमेव समीचीनं। पूर्वोक्तं पदं तत्र किं परिसंख्या न च परिसंख्या विधिविषयत्वं। केवलं परिसंख्या विधिविषयत्वम् एव नास्ति, अपि तु अपूर्व परिसंख्यान, अपूर्व नित्य और परिसंख्यान त्रिविधा अपि अत्र त्रिविधा अपि विधिः निरस्ता। अपि च अध्ययन परिसंख्या अंगीकारे दोषान्तरमपि प्रसज्यते। अध्ययन विद्याकांक्षाया, अध्ययन संस्कृत स्वाध्याय विनियोगाकांक्षाया वा अर्थज्ञान फलान्वये सति तत्सिद्ध्यर्थं कर्म विचार रूप वेदांत श्रवणेऽपि अपेक्षतः आक्षेपतः प्राप्तिरस्ति अस्ति इति खलु वेदांत श्रवण विधिं परित्यज्य तदध्ययन विधि परिसंख्या विधिरंगीक्रियते। कथमिदम् उपपद्यते? तो वेदांत श्रवण विधि और वेदांत तत्र अर्थज्ञान फलान्वय अध्ययन विधि अत्र अध्ययन विधि भवति स्वाध्यायो ध्येतव्यः। अध्ययन विधि आकांक्षया अध्ययन संस्कृत स्वाध्याय विनियोग आकांक्षाया वा अर्थज्ञान फलान्वये सति तत्सिद्ध्यर्थं कर्म विचार रूप वेदांत श्रवणेऽपि आक्षेपतः प्राप्तिरस्ति। इति प्राप्तिरस्ति इति खलु वेदांत श्रवण विधिं परित्यज्य तदध्ययन संख्या विधिरंगीक्रियते। वेदांत श्रवण विधि आत्मा द्वारा अरे द्रष्टव्य श्रोतव्य। तो कथमिदम् उपपद्यते? यतो वेदांतानाम् अध्ययन प्रतिषेधे द्विविधस्यापि वेदांत श्रवणाः आक्षेपस्य अध्ययन विधि मूलस्य अप्रवृत्या वेदांत श्रवणस्य कुतो प्राप्तिर्न भवेदिति स्वोपजीव्य वेदांत श्रवण प्राप्ति विघातकत्वम् अपि अपरो दोषः स्यात्। तो यदि कर्म श्रवण विधि वेदांतानाम् अध्ययन प्रतिषेधे द्विविधस्यापि वेदांत श्रवणाक्षेपस्य अध्ययन विधि मूलस्य अप्रवृत्या वेदांतानाम् अध्ययन विधि प्रतिषेधः क्व भवति? आम्नायस्य क्रियार्थत्वात् अनर्थक्यमतदर्थानां वेदांत श्रवणस्य कुतोपि प्राप्तिर्न भवेदिति स्वोपजीव्य वेदांत श्रवण प्राप्ति विघातकत्वम् अपि अपरो दोषः स्यात्। कस्मिन्? अध्ययन विधि परिसंख्या विधि यदि अंगीक्रियते।
यदि स्वोपजीव्य विरोधित्वं विधीनां न दोषः तदा परिसंख्याम् उपजीव्य लब्धोन्मेषया वेदांत श्रवण अप्राप्त्या परिसंख्याम् उपमृद्य तत्र अपूर्व विधि पुनरुन्मज्येत। यदि स्व उपजीव्य विरोधित्वं विधीनां न यदि अपरः दोषः स्यात् तो नैवं दोषः नैष दोषः इति यदि कश्चित् ब्रूयात् तो यदि स्व उपजीव्य विरोधित्वं विधिना न दोषः तदा परिसंख्याम् उपजीव्य लब्धोन्मेषया वेदांत श्रवण अप्राप्त्या परिसंख्याम् उपमृद्य तत्र अपूर्व विधि उन्मुज्येत। तो यदि वेदांत श्रवण यस्मिन् स्वाश्रयत्व स्वोपजीव्य विरोधित्वं यदि दोषः न भवति परिसंख्यान विधि अनेन वेदांत श्रवणस्यैव बाधः तावद् भवति। यदि एवं दोषः न भवति तो तदा परिसंख्याम् उपजीव्य लब्धोन्मेषया परिसंख्यान विधि उपजीव्य वेदांत श्रवणस्य प्राप्तिः न भवति। परिसंख्याम् उपमृद्य परिसंख्यां विहाय तत्र अपूर्व विधिः पुनरुन्मुज्येत। तो तत्र पुनः अपूर्व विधिः प्रसक्ष्येत। तस्माद् उपजीव्य विरोधोपि अस्या स्त्रिदोष दुष्टाय चतुर्थो दोषः ततु पूर्वमेव त्रिविधा दोषः स्वार्थत्यागः परार्थग्रहणं प्राप्तबाधः। परार्थग्रहणं और परार्थग्रहणं स्वार्थबाधः इति प्राप्तबाधः इति त्रिसृषु दोषेषु चतुर्थः पुनरायाति। चतुर्थः दोषः किम्? उपजीव्य व्याघातः। उपजीव्य व्याघात दोषः पुनरुन्मुज्येत। तो त्रिदोषः उपजीव्य विरोधो अपि उपजीव्य व्याघातः उपजीव्य विरोधः अपि चतुर्थः दोषः अत्र संप्राप्यते। ननु अयमेव दोषः परिहार ग्रंथेन उच्यते। अनधीत तो ये दोषः परिहार ग्रंथेन पुरा ये दोषानां त्रिविधानां दोषानां परिहारः यथा एकैकं कृत्वा तत् अयमेव दोषः तत्र येषां परिहार विधौ चतुर्धा दोषः आयाति। अनधीत स्वाध्यायानां विचारा योगात्। अनधीत स्वाध्यायानां विचारा योगात्। अनधीत स्वाध्यायः तत्र तर्हि एव स्वाध्यायो ध्येतव्यः। स्वाध्यायस्य अक्षरग्रहणम् अक्षरग्रहणस्य अर्थज्ञानं फलम् अर्थज्ञानस्य विचारः फलम् अर्थज्ञानस्य विचारः फलम् पूजित विचार मीमांसा फलम्। तत्र अस्मिन् पक्षे विचारः इत्यनेन कर्म विचारः ब्रह्म विचारश्च उभयोरपि ग्रहणं भवति। परिसंख्यो विधेः दोषत्वेन उच्यते किंतु विचारा प्राप्तौ अनर्थ निर्णयाभावेन विद्यानुष्ठानासंभवात् पुरुषार्थ लाभः। तो तत्र अनधीत स्वाध्यायानां विचारा योगात् इति दोष यद्भवति तन्न इति ब्रूमः। अत्र वादी प्रत्यवस्थितः न इति ब्रूमः। न हि तत्र परिसंख्योपजीव्य विचार प्राप्तेः तया विघातो दोषत्वेन उच्यते किंतु उपजीव्य विचार प्राप्तेः विचारः परिसंख्योपजीव्यः तस्य तया विघातो दोषत्वेन अत्र न उच्यते किंतु विचारा प्राप्तौ अर्थनिर्णयाभावेन विचारं विना अर्थनिर्णय नाम तात्पर्य निश्चयः न भविष्यति। अर्थनिर्णयाभावेन विद्यानुष्ठानासंभवात् पुरुषार्थ लाभः। अर्थनिर्णयाभावेन विद्यायाः अनुष्ठानं न भविष्यति अनुष्ठानासंभवात् पुरुषार्थः लाभः। तत्र विद्यया वीर्यवत्तरं
भवति इति पक्षः अपि अत्र विचारणीयः। विचारप्राप्तौ अर्धनिर्णयाभावेन विद्यानुष्ठानासम्भवात् पुरुषार्थालाभः, तत्र पुरुषार्थलाभः न भविष्यति अस्मिन् पक्षे। वस्तुतः सोऽपि न दोषः, पुरुषार्थलाभः एवं न भवति इत्यपि दोषाय नहि। कथं नहि? यतो हि विचारं विना पुरुषार्थलाभः सम्भवे तदाक्षिप्त एव विचारे प्रवृत्त्या तल्लाभोपपत्ते। विचारस्य विचारं विना पुरुषार्थलाभः न भवति तो तदा आक्षिप्त एव विचारे प्रवृत्त्या तल्लाभोपपत्तेः। विचारे यत् या प्रवृत्तिः भवति, यदाक्षिप्तं भवति, यद् उक्ता विचारं विना यदुक्तं, विचारं विना पुरुषार्थलाभः न संभवति, तदानीं विचारे प्रवृत्तिः आक्षिप्त एव, तल्लाभोपपत्तेः दोषः नास्ति। विचाराभावेपि परमेश्वर प्रसादलब्ध विचाराभावेपि परमेश्वर प्रसादलब्ध सकल वेदांतार्थ ज्ञानम हिरण्यगर्भादि प्रणीत विद्या तद्वेद्य परब्रह्म रूप निर्णायक ग्रंथोपदेशादिना विद्यानुष्ठानोपयोगी अर्थज्ञानम आसाद्य विना विद्यानुष्ठानेन पुरुषार्थ लाभोपपत्तेः। यद् विचारं विना पुरुषार्थ लाभः न भवति यत् प्रोक्तं तो विचाराभावेपि परमेश्वर प्रसाद लब्ध सकल वेदांतार्थ ज्ञानम। अत्र परमेश्वर अनुग्रहेण ये वेदांतार्थ ज्ञानम परमेश्वरस्य प्रसादादपि लभ्यते। तत्र अक्षरग्रहणं यद्यपि न स्यात्, अर्थज्ञानं वेदस्य अर्थं तत् प्रोक्तं परमेश्वरेण गीतासु। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेद विदेव चाहम्। जी। एवं परमेश्वर प्रसाद लब्ध सकल वेदार्थ ज्ञानम हिरण्यगर्भादि प्रणीत विद्या तद्वेद्य परब्रह्म रूप निर्णायक ग्रंथोपदेशादिना। तो हिरण्यगर्भ प्रणीत विद्या, अत्र हिरण्यगर्भादि प्रणीत विद्या भवति ये कार्यब्रह्मणः उपासना विषयकम्। हिरण्यगर्भादि प्रणीत, हिरण्यगर्भ आदि इत्यनेन हिरण्यगर्भस्य अन्येपि उत्तरवर्तिनः हिरण्यगर्भ पारंपरिकेभ्यः या विद्या प्रणीता तद्वेद्य तेन यः परब्रह्मणः यत् स्वरूपं ज्ञायते तस्य निर्णायक ग्रंथोपदेशादिना। साक्षात् वेदस्य तत्र स्वाध्यायो ध्येतव्यः इति केवलं तु वेदपरमेव। अस्मिन् उपदेशसाहस्र्यां भगवता प्रोक्तं, भगवता भाष्यकारेण भगवत्पूज्यपादेन स्मृत्यादिभिः लब्ध परमात्म लक्षणः। स्मृत्यादीनाम् अत्र हिरण्यगर्भादि प्रणीत विद्यात् तद्वेद्य परब्रह्म रूप निर्णायक ग्रंथोपदेशिना उपदेशादिना विद्यानुष्ठानोपयोगी अर्थज्ञानम् आसाद्य विद्यानुष्ठानेन पुरुषार्थ लाभोपपत्तेः। तेन विद्यानुष्ठानोपयोगी अर्थज्ञानं प्राप्यते, विद्याया अनुष्ठानेन तेन पुरुषार्थ लाभः भवति। नहि एकेन मोक्षुणा सकल वेदांत प्रतिपादिता सर्वापि विद्यानुष्ठेया येन सकल वेदांतार्थ ज्ञानं तेन लब्धुं न शक्यम् इति विचारो अन्विष्येत। तो एक एव मुमुक्षुः ये सर्वं कृतोपास्ति वेदान्तिनां विषये एवं प्रोक्तम्। एकेन मुमुक्षुणा सकल वेदांत प्रतिपादिता सर्वापि विद्या, तत्र केषाञ्चित् मते सर्व उपासना खट्त्रिंशत् यद्वद्वात्रिंशत् परिमिताः विद्याः सन्ति उपनिषत्सु। दहर विद्या, अव्यक्त विद्या, मधुब्राह्मणम् और किं शारीरक ब्राह्मणम्, एकैकस्मिन् ब्राह्मणे एकैका विद्या वर्तते। तो एकेनैव मुमुक्षुणा सकल वेदांत प्रतिपादिता सर्वापि विद्या अनुष्ठेया न भवति। येन सकल वेदांतार्थ ज्ञानं तेन लब्धुं न शक्यम् इति विचारो अन्विष्येत। एकैव विद्या परविद्या अनुष्ठेया।
विकल्पो विशिष्टफलत्वात् इति अधिकरणन्यायात्। एकेनैव परविद्यानुष्ठान अनुष्ठेया विकल्पो विशिष्टफलत्वात् इति अधिकरणन्याय। तदुपयोगी अर्थज्ञानं तु उपदेश पर हैरण्यगर्भकल्पादिना सुलभम् एव। ये एकस्यैव विद्यायाः यथा आदित्ये उद्गीतबुद्धिः क्रियते, आदित्ये उद्गीतबुद्धिः तत्र सर्वापि विद्योपयोगी एकस्मिन्नेव अधिकरणे वर्तते। आसीनः संवात् न प्रतीकेन हि सह ब्रह्मदृष्टिरुत्कर्षात् किं दिशः किं यत्रैकाग्रता तत्र विशेषात्। येषु अधिकरणेषु एकविद्या परं सर्वम् एव तस्मिन् समाविष्टम्। वस्य कृते हेतुर्जेत्वा इत्यादि आरभ्य आसमन्तात् सम्पूर्णं वेदराशिम् अधीत्य अक्षरग्रहणं कृत्वा षडङ्ग वेदाध्ययनं पदार्थानाम् अवगतिः स्यात्। तदनन्तरं पूजितविचारः, कर्मविचारः, धर्मविचारः तत्सर्वेण एकैव विद्या एकस्मिन्नेव स्थले एकेनैव मोक्षणा अनुष्ठातुं शक्यते। सर्वापि विद्या एकैकं कृत्वा अनुष्ठातुं न शक्यते, विद्याम् अनुष्ठातुं न शक्यते। अतएव येन सकलवेदार्थज्ञानं तेन लब्धुं विचारो अन्विष्येत एकेनैव परविद्यानुष्ठेय च विकल्पत्वात् विकल्पो विशिष्टफलत्वात् इति अधिकरणन्यायात्। तदुपयोगी अर्थज्ञानं तु उपदेश हिरण्यगर्भकल्पादिना सुलभमेव। हिरण्यगर्भ तत्र कल्पादिग्रन्थेषु उपासना उपयोगी सर्वापि विद्या लभ्यते। ननु नावेदमिन्मनुते तं बृहन्तम् इति श्रुतिः अवेदेनैव। अत्र पुनः केवलं हिरण्यगर्भकल्प इत्यादिना हिरण्यगर्भपरम्परया यदा अस्माकं भवति नारायणं पद्मभवं वसिष्ठं शक्तिः पराशर इत्यादि कल्पनाया यद्वा हिरण्यगर्भः भवति मरीच्यादीन् एकैकस्य ऋषेः तत्र परंपरा भिन्नं भिन्नं वर्तते। बृहदारण्यके येषां ऋषीणाम् उल्लेखः वर्तते। समासाञ्जीवी पुत्र इत्यादि आरभ्य इत्यन्तं हिरण्यगर्भ सनक इत्यादि क्रमेण बृहदारण्यके वंशब्राह्मणे एतेषां ऋषीणाम् एकैकस्य ऋषेः पृथक् पृथक् विद्या आसीत्। तासां संग्रहः भवति बृहदारण्यके। एकेन यदि कश्चित् मुमुक्षुर्हि नाम यः पुरुषार्थम् इच्छति, यः पुरुषार्थः आत्मज्ञानेन सर्वानर्थनिवृत्तिः परमानन्दप्राप्तिः इति यावत् स्वीकृतम्। नावेदमिन्मनुते तं बृहन्तम् इति श्रुतिः। अवेदनेन परमेश्वरज्ञानं न संभवति इति एतत्परा न भवति। अत्र वादिना आशंकितं यत् ननु नावेदवित् मनुते तं बृहन्तम् ये श्रुतिः वर्तते तो अनधीतवेदस्य ब्रह्मविचारः न संभवति। मनुते जानाति। विचारणी तन्नियोगः किं वर्तते, किमासीत्? तस्मात् अनधीत वेदान्तानां विचारायोगात्। मूले भाष्ये श्रीकण्ठाचार्यः लिखति अनधीत वेदान्तानां विचारायोगात्। अत्र अनधीत वेदानां वेद आचार्यः अधीत वेदः। अत्र अधीत वेदः अधीत वेदान्त इति कश्चित् भेदः आपतति। नावेदमिन्मनुते तं बृहन्तम् इति श्रुतिः। अवेदनेन परमेश्वरज्ञानं न संभवति एतत्परा न भवति। कथं न भवति? वेदानुसारी आगमादिना तज्ज्ञानदर्शनात्। वेदानुसारी आगमादिना तज्ज्ञानं भवति। नावेदमिन्मनुते तं बृहन्तम्।
तो अवेदवित् तं बृहन्तं न मनुते इति अत्र अवेदेन वेदाध्ययनरहितेन परमेश्वरज्ञानं न भवति इत्येतत्परा ये श्रुतिः न भवितुमर्हति। कथं? तस्य हेतुः वेदानुसारी आगमादिना तद्ज्ञानदर्शनात्। वेदानुसारी आगमादिभिः गुरुमुखादिभिः अपि तद्ज्ञानं भवति। परमेश्वर ज्ञानं न संभवति इत्येतत्परा किन्तु वेदोक्तप्रकारेणैव स ज्ञातुं शक्यः। तद्ज्ञानदर्शनात् वेदानुसारी आगमादिना तद्ज्ञानदर्शनात् किन्तु वेदोक्तप्रकारेणैव स ज्ञातुं शक्यः न तु शुष्कयुक्तिसमर्थितप्रकारेण इति एतत्परा। नावेदविद् मनुते तं बृहन्तम् अस्य अर्थ वेदवित् इत्यस्य अर्थे अधीतवेदाः एव ब्रह्माणं जानन्ति इत्येव भवति। कथम्? जी अवेदेन परमेश्वर ज्ञानं न भवति इति अस्मिन् अर्थे अस्य श्रुतेः तात्पर्यं नास्ति। नावेदविन् ये संपूर्णं मन्त्रं स्मर्यते भवता? नहीं समीचीनं। नावेदविन् मनुते तं बृहन्तं ये मन्ये श्रुतिवाक्यं वर्तते यद्वा ये वाक्यं वर्तते ब्राह्मणवाक्यं वा? तत्र नावेदविन् मनुते तं बृहन्तम् अस्य अर्थः एवं न भवति अवेदनेन परमेश्वरज्ञानं न संभवति। परमेश्वरं ज्ञानं श्रुति वेदानुसारी आगमादिना अपि तद्दर्शनम्। अस्य उदाहरणं मया दीयते। यः पुरुषसूक्तं जानाति, पुरुषसूक्तं येन गुरुमुखात् कस्मिन् अध्याये वर्तते? दशमे अध्याये पुरुषसूक्तं कस्मिन् अध्याये वर्तते संहितायाः? न जानामि। येन श्रावणी उपाकर्म प्रयोगपूर्वकं ब्रह्म वेदारंभपूर्वकं उपनयनानन्तरम् उपनयने वेदारंभस्य उपनयने नरभावः तदनन्तरं येन संपूर्णम् इखेत्वा इत्यादि आरभ्य और क्लिवे स्मर इत्यन्तं संपूर्णं वेदम् अधीतम्। 1920 मंत्राः येन गुरुमुखात् अक्षरग्रहणं कृतम्। स पठति वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेवं विदित्वा किं वर्तते? तम एवं विदित्वा मूले वर्तते तमेव विदित्वा वा? तमेव विदित्वाति मृत्युमेति नान्यः पन्थः विद्यते यनाय। एवकारः वेदम् अधीत्य वेदे किम् अधीयते? कश्चित् एवम् उदाहरणार्थं कश्चित् अधीतवेदः सत्वधीतवेदः कथयति वेदे किम् अधीयते? यदि केवलम् अक्षरग्रहणं कृतं स्वाध्यायोऽध्येतव्यः इत्यस्य अक्षरग्रहणम् एव तावत् फलं भवति। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् अहम् एनं महान्तम् अक्षरं पुरुषं वेद। कीदृशम् अस्ति? आदित्यवर्णं स्वप्रकाशः आदित्यवर्णं तमसः परस्तात् अज्ञानं तदज्ञानप्रसुप्तं यत् तमः जातं तमिश्रं तम् अपसारयति। आदित्यवर्णं तमसः परस्तात् तमेव विदित्वा अतिमृत्युमेति। तं विदित्वा अत्र काकाक्षी न्यायः चलति, देहरी दीप न्यायः वा। यत् न वेदविन् मनुते तं बृहन्तम् अस्य श्रुतेः तात्पर्यं येन अत्र संपूर्णं वेदम् अधीत्य अस्य प्रयोजनं नास्ति। अस्ति वा? बृहन्तं ब्रह्म तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते अनाय। मृत्युं मत्येति मोक्षः भवति, तं विदित्वा एव मोक्षः भवति इति तत्र प्रोक्तं, वेदे प्रोक्तम्। अस्य अर्थज्ञानं यदि नास्ति तर्हि तस्य अर्थज्ञाने अपि अन्तर्भावः नास्ति। ये सर्वे जनाः अहम् एवं विधं ब्रह्म जानाति वेद अहम् इति सर्वेपि पाठिनः वेदपाठिनः एवं न जानन्ति। अर्थस्फुरणं न भवति कस्यापि।
भवति वा? नहीं, न अर्थस्मरणपूर्वकं। भवति। वेदाहमेदं पुरुषं महान्तम् इत्यस्य अर्थज्ञानं भविष्यति अक्षरग्रहणानन्तरम्। अक्षरग्रहणे जी जाते अर्थज्ञानं भवति, अहम् एवं विधम् अक्षरं पुरुषं वेद। जी तदनन्तरं भवति तात्पर्यग्रहणं। तात्पर्यग्रहणम् अपि येन सम्पूर्णं वेदं स्वात्माभेदेन अस्य अभ्युपगतिः कथं भविष्यति? यश्चासौ आदित्ये पुरुषः सोऽहमस्मि। जी तदनन्तरं भविष्यति अन्तिमे अध्याये 44तमे अध्याये यदानीं स एव अर्थज्ञानं शब्द अक्षरग्रहणं जातम्, अर्थज्ञानं जातं, तदनन्तरं तात्पर्यनिश्चयः पूजितविचारः क्व भवति मीमांसायां? सम्पूर्णस्य वेदस्य यद्वा वेदान्तानां स्वात्माभेदेनभ्युपगतौ तात्पर्यं वेदज्ञाने तात्पर्यं तत्र भवति पूषन्नेकर्षे यमसूर्यप्राजापत्य व्यूहरश्मिन् समूहतेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि यौसा वसौ आदित्ये पुरुषः सोऽहमस्मि। अत्र जी भवति तात्पर्यज्ञानम्। जी केनचिद् केवलं शुकस्थलपठितं रुकस्थलपठितवत् सम्पूर्णं वेदराशिः उरीकृतं चतुस्सस्वराः और सम्पूर्णं अध्येतुं समर्थः, किन्तु तस्य अर्थज्ञानं न भवति। जी जी एकेन केवलम् इति मात्रं गुरुमुखात् अधिगतं। पूषन्नेकर्षे यव्यूहरश्मीन् समूह तेजः इत्यस्य तात्पर्यम् अधिगतम् और सूर्ये अक्षरब्रह्मणः उद्गीतबुद्धिर्वा नारायणबुद्धिर्वा भगवते सूर्यनारायणे सूर्यस्य भगवतः उपासनया न वेदैरशून्यः त्रिभिरेति शून्यः त्रिभिरेति सूर्यः। प्रातः काले ऋग्मयं मंडलम, मध्याह्ने जी यजुर्मयं मंडलम, सायंकाले तो एव तत्सर्वं गुरुमुखात् परमेश्वरस्य अनुग्रहात् ग्रंथान्तरेभ्यः येन केवलम् अर्थमात्रम् अधीतम्। जी तस्यापि वेदानुसारी किन्तु स्यात्। तत्र वेदविरोधी वेद ये तत्र के सन्ति अस्माकं सुरेश्वराचार्य भाष्यकार भगवान् भाष्यकारः जी तत्सर्वं श्रुत्य अविरोधेन इति शतशः उद्घोषितम् अस्माभिः जी इति शतशः उद्घोषितं। श्रुतिविरोधात् मापि नैव स्यात्, किन्तु वेदानुसारी आगमादिनापि तज्ज्ञानदर्शनात्। आदित्यादौ उद्गीतबुद्धिः ब्रह्मबुद्धिः तत्र असावादित्यो ब्रह्म इति केवलम् इति मात्रमपि गुरुमुखात् अधीत्य आदित्ये ब्रह्मबुद्धिः बुद्धिं कर्तुं शक्नोति। तो नैषा तर्के तत्र शुष्कयुक्तिसमर्थितप्रकारेण इति एतत् परा नावेदविन्मनुते तं बृहन्तम् अस्य श्रुतेः तात्पर्यं भवति नैषा तर्केण मतिरा शुष्कयुक्तिसमर्थितप्रकारेण अस्य ज्ञानं न भवति, किन्तु वेदोक्तप्रकारेणैव स ज्ञातुं शक्यः। अवेदवित् इत्यस्य अर्थः केवलं वेदेनैव नहि, किन्तु वेदस्य अर्थज्ञानं यदि तात्पर्यज्ञानं वा उपायान्तरेण अपि भवति, जी स च उपायः यदि वेद अविरोधी श्रुति अविरोधी उपायः जी श्रुति अविरोधी उपायेन भवति तर्हि तादृशेन ज्ञानेन तं बृहन्तं मनुते। यदि वेदविरुद्धमार्गम् आसाद्य वेदविरुद्धेन मार्गेण तं बृहन्तं न मनुते इति अस्य श्रुतेः अस्मिन् अर्थे तात्पर्यं वर्तते। ये अपय्य दीक्षित महाभागानां मते एवमस्ति। जी नैषा तर्केण मतिरापनेया अन्येनैव सुज्ञानाय प्रेष्ठा इति श्रुत्यन्तरैकार्थ्यात्। नैषा तर्केण मतिरापनेया सुविज्ञयुत अणुरेषद ये प्रोक्त अन्येनैव सुज्ञानाय प्रोक्त अन्येनैव सुज्ञानाय प्रोक्तानि प्रेष्ठः इति केवलं तर्केण तात्पर्यनिश्चयं कृत्वा अस्य श्रुतेः नावेदविन्मनुते तं बृहन्तम् इति उभयोः ऐकार्थ्यात्। तत्र याचितमण्डनन्यायेन
नैषा तर्केण मतिरापनेया इति श्रुतिः नावेदमिन्मनुते तं बृहत्तम इति श्रुतेरुपोद्बलकत्वेन अत्र उपस्थापयति शिवार्गमणि दीपिकाकारः। ननु एवं तर्हि एतावता स्पष्टं भवति न वा? जी ननु एवं तर्हि किञ्चित् अद्य मयापि अष्टमी पूजा क्रियते। ननु एवं तर्हि पुरुषार्थासम्भव इत्यस्य वेदान्ताध्ययनस्य प्रतिषेध्यत्वे तदर्थविचारे कस्यापि प्रवृत्त्या सम्भवात् विचारशास्त्रारम्भो निष्फलः स्यात् इत्यत्र तात्पर्यम् अस्तु स्यादेतत्। अत्र वादी प्रत्यवस्थितः तो एवं तर्हि पुरुषार्थासम्भवः इत्यस्य वेदान्ताध्ययनस्य प्रतिषिद्धत्वे तत्र वेदान्ताध्ययनस्य अत्र प्रतिषेधः प्राप्यते। यदि उपायान्तरेण अपि विध्यन्तरेण अपि ब्रह्मज्ञानम् आत्मज्ञानं वा भवति तर्हि किमर्थं पुरुषार्थ प्राप्तिर्भवति? तो तत्र अर्थविचारे कस्यापि प्रवृत्तिर्न भविष्यति। वेदान्ताध्ययनस्य प्रतिषेधः अनेन प्राप्यते। पुरुषार्थः सम्भव इत्यस्य वेदान्ताध्ययनस्य प्रतिषिद्धत्वे अत्र प्रतिषेधः प्राप्यते। तदर्थविचारे अर्थविचारः अपि अन्यत्रस्मात् यदि भवति वेदात् अनधीतवेदस्यपि यदि अर्थज्ञानं भवति तो कस्यापि तत्र प्रवृत्तिः न सम्भविष्यति। विचारशास्त्रारम्भो निष्फलः स्यात्। तत्र विचारः अर्थज्ञानाभावे विचारः नास्ति और अक्षरग्रहणाभावे अर्थज्ञानं नास्ति। अक्षरग्रहणं स्वाध्यायोऽधीतव्यः इति तव्यविधिः पूर्वमेव भविष्यति। अक्षरज्ञानं तत्र स्वाध्यायोऽधीतव्यः इति विधिम् अनुसृत्य एव अक्षरज्ञानं भविष्यति। निष्फलः स्यादिति तत्र तात्पर्यं स्यादेतत्। तो अत्र सिद्धान्तिना स्वमतं स्थाप्यते। अध्ययननियम परिसंख्यया केषाञ्चित् वेदान्ताध्ययनाभावेन तद्विचारे प्रवृत्त्यभावे अपि अन्येषां प्रवृत्त्या विचारशास्त्रारम्भ साफल्यात् तन्नैष्फल्यदोषप्राप्तिः। तत्र एकः वाक्यं वर्तते तस्य शुकादीनां तु शुकादीनाम् अर्थवादमात्रम्। एक आख्यायिका वर्तते शुकदेवः क्वचित् शुकादीनां तु शुकादीनां श्रवणम् अर्थवादमात्रम्। शुकः वामदेवः इत्यादि येषां यत् श्रवणं गुरूपसदनं वेदान्तश्रवणं यत् प्रोक्तं तत्र केवलं मर्यादा निर्वाहाय एव प्रोक्तम्। वे जन्मना एव प्रतिभात वेदार्थाः जन्मना एव प्रतिवाद वेद तात्पर्याः अभूवन्। स्यादेतत् अध्ययन नियम परिसंख्या केषाञ्चिदेव वेदाध्ययनाभावेन केषाञ्चिदेव शुकवामदेव रैवत आरुणि निषभ रैवत आरुणि ऋषभ प्रभृतीनाम् एव तावत् केषाञ्चिदेव तद्भवति। भरतः येषामेव अध्ययनाभावेऽपि विचारे प्रवृत्तिः अध्ययनाभावेन अपि तद्विचारे प्रवृत्तिः आसीत् दृष्टम्। ऋभुनिदाघः भरतः संवर्तः आरुणिः शुकः वामदेवः एतेषां वेदाध्ययनाभावेन तद्विचारे प्रवृत्त्यभावः तदभावेऽपि वेदाध्ययनाभावेऽपि तद्विचारे प्रवृत्ति अभावे तद्विचारे प्रवृत्ति अभावे अपि अन्येषां प्रवृत्त्या येषां तत्र प्रवृत्तिः न भवति केषाञ्चिदेव तत्र सर्वेषामेव एवं नियमः स्यादिति न शक्यते। एवं नियमयितुं न शक्यते। विचारशास्त्रारम्भ साफल्यात् तन्नैष्फल्यदोष प्रसक्तिः। अध्ययनाभावेन केषाञ्चित् वेदान्त अध्ययन नियम परिसंख्यया केषाञ्चित् वेदाध्ययनाभावेन तद्विचारे प्रवृत्तिः
अभावेपि अन्येषां प्रवृत्तिः, येषां तद्विचारे अध्ययनाभावेन तद्विचारे प्रवृत्तिः न भवति इति अन्येषां प्रवृत्त्या अन्ये तु प्रवृत्ता भवन्त्येव। विचारशास्त्रारम्भ साफल्यात् तत्र विचारशास्त्रारम्भ साफल्य तत्र विचारशास्त्राफल्यं साफल्यं प्राप्यते। वेदांताध्ययन केचित् वेदांताध्ययनाभावेन तद्विचारे प्रवृत्त्याभावे अत्र अध्ययननियम परिसंख्या अध्ययनं भवति। वेदांताध्ययनम् एकः और वेदान्तश्रवणम् अपरः भवति। वेदान्तश्रवणं तद्भवति अध्ययननियम परिसंख्या अध्ययनम् आसमन्तात् त्रिकाण्डाशीर्षस्य अध्ययनं। वेदांताध्ययनं भवति केवलम् उपनिषद्भागानाम् उपनिषद्भागस्य एव अध्ययनम्। अग्रे भाष्ये वक्ष्यति कि केवलम् उपनिषद्भागस्य एव परमेश्वरस्य प्रतिपादकत्वात् तत्र एव श्रुति इति पदस्य औपचारिकः अर्थः। अध्ययननियमपरिसंख्यया केषाञ्चित् वेदाध्ययनाभावेन तद्विचारे प्रवृत्त्याभावे अपि अन्येषां प्रवृत्त्या विचारशास्त्रारम्भसाफल्यात् विचारशास्त्रारम्भः तेषां सफलं। विचारस्य साफल्यं किं भवति? पुरुषार्थः। तत्पुरुषार्थः तेषाम् अध्ययनं यद् शुकस्य अनपेतकृत्यं। शुकः कीदृशः आसीत्? अनपेतकृत्यं। ये नित्यब्रह्मचारिणः आसन् सन्ति सनन्दन सुजात, तो एतेषामपि गृहस्थाश्रम अस्वीकारात् इमेपि कर्मसु अनधिकृता। कर्मसु अनधिकृताः ये अन्येपि ये अत्र कश्चित् अधिकरणं वर्तते विशेषानुग्रहात् च इतरः जायात्। अत्र अवधूतवृत्त्या नग्नचर्यादिषु लग्नाः निरतानामपि विद्यया यदि सविद्याकाः सन्ति विद्यया एतेषाम् उद्धारः भवति। तो तत्र गुरुकुलवास अध्ययनादि विना अपि येषां ब्रह्मविचारे प्रवृत्ति विचारशास्त्रारम्भ साफल्यं। ब्रह्मविचारे यत् प्रवृत्तिर्भवति तस्य अभावेपि येषां विचारस्य फलं पुरुषार्थः प्राप्तमेव तन्नैष्फल्यदोषप्रसक्तिः अध्ययन संख्या इति पक्षे ये अध्ययननियमपरिसंख्या एव भवति। अध्ययनस्वरूपपरिसंख्या अध्ययनपरिसंख्या यद्भवति अध्ययनपरिसंख्यायां कर्मभावस्य अध्ययनम् और ब्रह्मभावस्य अध्ययनं स्वाध्यायः तदनन्तरं कर्मभागः तदनन्तरं इति परिसंख्या तत्र व्यावृत्य परिसंख्यानं नाम व्यावर्तनम् अन्यान् व्यावृत्य तत्र संख्या एव भवति नाध्ययनस्वरूपपरिसंख्या। तथा हि नियमविदितः प्राप्तस्य तर्कितस्य वा परिसंख्या नियमपरिसंख्या अन्यतः प्राप्तस्य तर्कितस्य वा परिसंख्या स्वरूपपरिसंख्या। श्वः नियमपरिसंख्या अध्ययनस्वरूपपरिसंख्या और अध्ययनपरिसंख्या इति द्विविधः पक्षः प्रसज्यते। द्विविधौ पक्षौ प्रसज्यतः अध्ययनपरिसंख्या और अध्ययन स्वरूप परिसंख्या। अध्ययन स्वरूप परिसंख्यायां ये अनधीत वेदाः उपायांतरेण यत् पुरा प्रोक्तं परमेश्वर अनुग्रहेण एकः, द्वितीयः पुरुषार्थ तत्र अनुभवेकेन और हैरण्यगर्भ कल्पैः प्रणीत शास्त्र ग्रंथोपदेशेन हिरण्यगर्भादि प्रणीत विद्या तदवेद्य पर पुरुष सूक्तम विष्णुपुराणे पुरुष सूक्त मंत्रेण इव ध्रुवः नारायणं भगवतं विष्णुं स्तौति। तत्र ध्रुवस्तुतिः श्रीमद्भागवते ध्रुवस्तुतिः भिन्नं वर्तते।
युन्तः प्रविश्यं वाचिमां प्रसुप्तां ये भागवतस्य ध्रुवस्तुतिः वर्तते। जी जी विष्णुपुराणस्य ध्रुवस्तुतिः तत्र केवलं पुरुषसूक्तस्य एव अर्थः वर्तते। जी जी सूक्त पुरुषसूक्तस्य अर्थात्मके तत्र पुरुष विष्णुपुराणमात्रम् अधीत्य पुरुषसूक्तस्य अर्थावगतिः भवति। जी पुरुषसूक्तस्य अर्थं ज्ञात्वा तदनन्तरं तत्र तात्पर्यनिश्चयश्च भवति। जी तात्पर्यनिश्चये सति एतेषाम् अक्षरग्रहणादि स्वाध्यायविधिः स्वाध्यायोऽध्येतव्यः इति विधेः तत्र अन्योन्य समर्पकत्वं यद्वा एतेषां किं समर्पकत्वं न सिद्ध्यति। जी अस्य पक्षे वादिना यथा शङ्कितं तत् केषाञ्चित् एव भवति, सर्वेषां न। जी साधारणतया तु अयमेव नियमः। जी इहापि ब्रह्मचर्यं परिसमाप्य नाम समावर्तनं। समावर्तन वेदं गुरुकुले वेदाध्ययनं विधाय तदनन्तरं गृही भवेत्। जी गुरुकुले यदधीतं तत् अनुष्ठेयं, तत् कर्मणा तदनन्तरं भवति कर्मविचारः। जी अध्ययनं परिसमाप्य गृही भवेत्, गृहात् वनी भवेत्, वनात् प्रव्रजेत्। यदि वेतरथा यदि वा इतरथा ब्रह्मचर्यादेव प्रव्रजेत्, गृहस्थात् वा वनात् वा। और जी वनात् वा तत्र पुनः नियमः भवति, यदि वेतरथा ब्रह्मचर्यादेव प्रव्रजेत्, गृहात् वा वनात् वा। और तदनन्तरं भवति यदहरेव विरजेत् तदरेव जी प्रव्रजेत्। यस्मिन् दिने वैराग्यं जायते, जी यस्मिन् दिने वैराग्यं, ये अस्माकं पक्षः, अत्र तु न लिखितम्। अत्र प्रायशः सगुण परमेश्वरस्य शिवस्य एव सगुणस्य एव ब्रह्मपरत्वं इति पक्षं पुरस्कृत्य श्रीकण्ठाचार्येण भाष्यं निर्मितम्। जी अस्माकं पक्षे यदि वेतरथा ब्रह्मचर्यादेव प्रव्रजेत्। ब्रह्मचर्यादेव नाम तत्र अधीयताम् अध्ययनं परिसमाप्य सम्पूर्णं न ध्येयं, केवलम् उपनिषद्भागम् अधीत्य प्रव्रजेत्। जी अस्मिन् पक्षे श्रुति इति पदस्य उपनिषत्सु एव उपचारः। गृहस्थात् वा, गृहस्थात् कर्मणा अनभिसम्पद्यमानः, कर्मणा सम्पद्यमानः, जी सम्पद्यमानः अपि प्रव्रजेत्। वनात् वा, वानप्रस्थाः उपासनायां निरताः भवन्ति, जी उपासनां परित्यज्य ततोपि परिव्रजेत्। तत्र मुख्यत्वात् पुरुषार्थस्य, अन्त्यपुरुषार्थस्य मुख्यत्वात् तत्र आश्रमादि नैरपेक्षेणैव अन्त्याश्रमोचिते प्रविशेत इति अस्मदादीनां। शाङ्करमते एवं मर्यादा भवति। जी तेषां मर्यादा केषाञ्चिदेव विशिष्टानाम् एवं ते जन्मान्तरीय संस्कारसम्पन्नाः। इह जन्मनि येषां श्रूयते केचन माधवाचार्य पूर्णप्रज्ञ आचार्याः आसन्, स 5 वर्षीयः सम्पूर्णम् अधिगतवान्। अस्माकम् आचार्याः चतुर्दशमे वर्षे सम्पूर्णं वेदाङ्गम् उरीकृत्य तदनन्तरं प्रकाशिताः। ते केषाञ्चित् एवं भवति, सर्वेषां न। जी ओम नमः प्रणवार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिं। नारायण प्रणम्यन्ते स्वामीजी, प्रणम्यन्ते।